श्री महामृत्युंजय स्तोत्रम् श्री गणेशाय नमः। ओम अस्य श्री महामृत्युंजय स्तोत्र मंत्रस्य श्री मार्कंडेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युंजयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। ओम रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। ओम रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। ओम रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं
किं न मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं न मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं न मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं न मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं न मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं न मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं न मृत्युः करिष्यति ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं न मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं न मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं न मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं न मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषध्वजं नमामि शिरसा देवं किं न मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं न मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं न मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं न मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं न मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं न मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं न मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं न मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं न मृत्युः करिष्यति ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं न मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं न मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं न मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं न मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषध्वजं नमामि शिरसा देवं किं न मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं न मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं न मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं न मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं न मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं न मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं न मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं
नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं
लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वतीप्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति
आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलय स्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। इति श्री महामृत्युंजय स्तोत्रम् श्री महादेवार्पणमस्तु। ओम श्री सांब सदाशिवाय नमः।